परमात्मने नमः अथ प्रथमोऽध्यायः धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जया सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढन् दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवी पश्यैताम् पाण्डुपुत्राणाम् आचार्यमहतीं च भो व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् कुरुजित्पुसिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौधाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः तु अस्माकन्दुविशिष्टाय सान्निबोधद्विजोत्तम नायका मम सैन्यस्य सन्न्यासन्तान् ब्रवीमिते भवान् भीष्मश्च कर्णश्च नृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलम् भीष्माभिरक्षितम् पर्याप्तन्तिदमेतेषां बलम् भीमाभिरक्षितम् अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् गुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानक सहसैवाप्यहन्यन्त शब्दस्तुमुलो भवत् ततश्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यौ ऋषी एषो देवदत्तन्दनञ्जयः पौरन्दौ महाशङ्खम् भीमकर्मावृपोदरः अनन्तविजयं राजा पुत्रो युधिष्ठिरः नकुलः सहदेवश्च जुहोषमणिपुष्पकौ काश्यश्च परमेश्वासः श्रीखण्डी च महार्हः दुष्टजुम्नो विराटश्च सात्यकेश्चापराजितः जुपदो द्रौपदेयाश्च सर्वसः पृथिवीपदे सौभद्रश्च महाबाहुः शङ्खान् दद्मुक्पृथक् पृथक् सघोषोद्धार्तराष्ट्राणाम् हृदयानि व्यदारयन् नभश्च व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा भार्थराष्ट्रान् कपि ध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषी तदा वाक्यम् ह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रसंस्थापयमेच्छित यावदेतान्निरीक्षेऽहम् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योध्यमानानवेक्षेऽहम् य एतेऽत्र समागताः तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तोर्षी केशो गुडाकेशेन भारत सेनयोर्भयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिकाम् उवाच पार्थपश्यैतान् समवेतान् कुरूमिति तत्रापश्यत्सितान् पार्थः पितॄन् पिता आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखिंस्तथा शशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्देयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विशिदन्निदमब्रवीत् अर्जुनौ वाज दृष्ट्वेमं स्वजनन् कृष्ण वियुत्सं समुपस्थितम् सीदन्ति मम घात्राणि मुखं च परिशुष्यति रेतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वं परिदह्यते न च शक्नो म्यवस्थातुं क्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमा भवे न काङ्क्षे कृष्ण न च राज्ञं सुखानि च किन्नो राज्येन गोविन्द किम्भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यम् भोगात् सुखानि च स इमेवस्थिता युद्धे च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान्नहन्तुमिच्छामि न तोपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते निहत्यधासराष्ट्रान्नः का प्रीति स्याज्जनार्दन पापमेवाश्रयेदस्मान् अत्वैतानाथदायिनः अस्मान्नार्हा वयं हन्तुं हासराष्ट्रान् स्वबान्धवान् स्वजनौ हि कथं हत्वा सुखिनस्याममाधव यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतन्दोषम् मित्रद्रोहे च पातम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतन्दोषं प्रपश्यद्भिर्जनार्जन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्णम् अधर्मो विभवत् अधर्मा विभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः श्रीषु दुष्टासुवार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलग्नाम् कुलस्य च वदन्ति पितरो येषां लुप्तपिण्डोरकत्र्याः दोषैरेतैः कुलग्नानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा हत्पापं कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रौ शस्त्रमाणयः दातराष्ट्रणे हन्युः सम्ये क्षेमतरम् भवेत् सञ्जयौ वाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थौ वाविशत् विसृज्य सशरं चापम् शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविशालयोगो नाम प्रथमोऽध्यायः